महालक्ष्मीर्महाकाली महाकन्या सरस्वती। महासरस्वती देवी भक्तानुग्रहकारिणी। ईशावास्या महामाया महादेवी महेश्वरी। स्वरलोकपरमा शक्तिर्मातृका जीवरूपिणी। नित्या सर्वगतानन्ता नित्यानन्दा निरञ्जना। नित्यप्रकाशिनी देवी स्वप्रकाशस्वरूपिणी। त्रिपुरा भैरवी विद्या हंसा वागेश्वरी शिवा। वाङ्मात्रा च महारात्रिः कालरात्रि त्रिलोचना। महाकाली कपाली सा महागौरी तिलोत्तमा। काली कराली विक्रान्ता कामाक्षी कामदा शुभा। चण्डिका चण्डरूपा च चामुण्डा लिङ्गधारिणी। त्रैलोक्यविजया।